ನಮಸ್ಕಾರ ನನ್ನೆಲ್ಲ ಆಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಮಂಗಳವಾರ. ಸ್ನೇಹಿತರೆ, ಇವತ್ತು ನರಸಿಂಹರ ಜಯಂತಿಯನ್ನು ನಾವು ಆಚರಣೆ ಮಾಡ್ತಾ ಇದ್ದೇವೆ. ವಿಶೇಷವಾಗಿ ನಮ್ಮ ಋಣಗಳನ್ನು, ಕಷ್ಟಗಳನ್ನು ಪರಿಹಾರ ಮಾಡಲಿಕ್ಕೋಸ್ಕರವಾಗಿ ನರಸಿಂಹ ದೇವರಲ್ಲಿ ಒಂದು ಶ್ಲೋಕವನ್ನು ನಾವು ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡೋಣ ಹೇಳ್ತಾ, ಈ ವಿಶೇಷವಾದ ಶ್ಲೋಕ ನಾನೀಗ ಆಲ್ರೆಡಿ ಹಾಕಿದ್ದೀನಿ. ಆದರೂ ಕೂಡ ಇವತ್ತು ಬಹಳ ವಿಶೇಷವಾದಂತಹ ದಿನ ಆಗಿರೋದ್ರಿಂದ, ನರಸಿಂಹರ ಜಯಂತಿ ಆಗಿರೋದ್ರಿಂದ ಮತ್ತೊಮ್ಮೆ ಈ ಶ್ಲೋಕವನ್ನು ನಿಮಗೋಸ್ಕರ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇನೆ. 21 ಬಾರಿ ಈ ಶ್ಲೋಕವನ್ನು ಕೇಳಿಸ್ಕೊಂಡು ನಮಸ್ಕಾರವನ್ನು ಮಾಡಿಕೊಳ್ಳಿ. ನರಸಿಂಹದೇವರ ಪೂರ್ಣ ಅನುಗ್ರಹ ನಿಮಗೆ ಪ್ರಾಪ್ತವಾಗುತ್ತೆ ಅನ್ನುವಂಥದ್ದು. ಈ ಶ್ಲೋಕದಿಂದ ನಿಮ್ಮ ಎಂತಹ ಋಣವಿದ್ದರೂ ಕೂಡ ಅದು ನಿಮಗೆ ದೂರವಾಗತ್ತೆ. ಆ ಋಣವನ್ನು ಮುಕ್ತಿ ಮಾಡಲಿಕ್ಕೆ ನರಸಿಂಹದೇವರ ಅನುಗ್ರಹವಾಗುತ್ತೆ ಅನ್ನುವಂಥದ್ದು. ನಮ್ಮ ಸರ್ವ ಪಾಪಗಳು ದೂರವಾಗತ್ತೆ ಅನ್ನುವಂಥದ್ದು ವೈಶಿಷ್ಟ್ಯತೆ ಈ ಒಂದು ಶ್ಲೋಕದಿಂದ. ಬನ್ನಿ, ಈ ಶ್ಲೋಕವನ್ನು ಪಾರಾಯಣ ಮಾಡೋಣ. ನಾನು ಪಾರಾಯಣ ಮಾಡ್ತೀನಿ, ತಾವು ಕೂಡ ಶ್ರದ್ಧೆಯಿಂದ ಶ್ಲೋಕವನ್ನು ಕೇಳಿಸ್ಕೊಳ್ಳಿ ಸ್ನೇಹಿತರೆ. ವಾಗೀಶಾಯಸ್ಯ ವದನೆ ಲಕ್ಷ್ಮೀರ್ಯಸ್ಯ ಚ ವಕ್ಷಸಿ ಯಸ್ಯಾಸ್ತೆ ಹೃದಯೇ ಸಂವಿತ್ತಂ ಶ್ರೀ ನೃಸಿಂಹಮಹಂ ಭಜೆ. ದೇವತಾಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಸಭಾಸ್ತಂಭಸಮುದ್ಭವಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಲಕ್ಷ್ಮ್ಯಾಲಿಂಗಿತವಾಮಾಂಕಂ ಭಕ್ತಾನಾಂ ವರದಾಯಕಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಆಂತ್ರಮಾಲಾಧರಂ ಶಂಖಚಕ್ರಾಬ್ಜಾಯುಧಧಾರಿಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸ್ಮರಣಾತ್ ಸರ್ವಪಾಪಘ್ನಂ ಕದ್ರೂಜವಿಷನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸಿಂಹನಾದೇನ ಮಹತಾ ದಿಗ್ವಿದ್ದಿಗ್ಭಯನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಪ್ರಹ್ಲಾದವರದಶ್ರೀಶಂ ದೈತ್ಯೇಶ್ವರವಿದಾರಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಕ್ರೂರಗ್ರಹೈः ಪೀಡಿತಾನಾಂ ಭಕ್ತಾನಾಮಭಯಪ್ರದಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ವೇದವೇದಾन्तಯಜ್ಞೇಶಂ ಬ್ರಹ್ಮರುದ್ರಾದಿವಂದಿತಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಇತ್ಥಂ ಯಃ ಪಠತೆ ನಿತ್ಯಂ ಋಣಮೋಚನಸಿದ್ಧಯೇ ಅನೃಣೋ ಜಾಯತೆ ಶೀಘ್ರಂ ಧನಂ ವಿಪುಲಮಾಪ್ನುಯಾತ್. ಸರ್ವಸಿದ್ಧಿಪ್ರದಂ ನೃಣಾಂ ಸರ್ವೈಶ್ವರ್ಯಪ್ರದಾಯಕಂ ತಸ್ಮಾತ್ ಸರ್ವಪ್ರಯತ್ನೇನ ಪಠೇತ್ ಸ್ತೋತ್ರಮಿದಂ ಸದಾ. ವಾಗೀಶಾಯಸ್ಯ ವದನೆ ಲಕ್ಷ್ಮೀರ್ಯಸ್ಯ ಚ ವಕ್ಷಸಿ ಯಸ್ಯಾಸ್ತೆ ಹೃದಯೇ ಸಂವಿತ್ತಂ ಶ್ರೀನೃಸಿಂಹಮಹಂ ಭಜೆ. ದೇವತಾಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಸಭಾಸ್ತಂಭಸಮುದ್ಭವಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಲಕ್ಷ್ಮ್ಯಾಲಿಂಗಿತವಾಮಾಂಕಂ ಭಕ್ತಾನಾಂ ವರದಾಯಕಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಆಂತ್ರಮಾಲಾಧರಂ ಶಂಖಚಕ್ರಾಬ್ಜಾಯುಧಧಾರಿಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸ್ಮರಣಾತ್ ಸರ್ವಪಾಪಘ್ನಂ ಕದ್ರೂಜವಿಷನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸಿಂಹನಾದೇನ ಮಹತಾ ದಿಗ್ವಿದ್ದಿಗ್ಭಯನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಪ್ರಹ್ಲಾದವರದಶ್ರೀಶಂ ದೈತ್ಯೇಶ್ವರವಿದಾರಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಕ್ರೂರಗ್ರಹೈः ಪೀಡಿತಾನಾಂ ಭಕ್ತಾನಾಮಭಯಪ್ರದಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ವೇದವೇದಾन्तಯಜ್ಞೇಶಂ ಬ್ರಹ್ಮರುದ್ರಾದಿವಂದಿತಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಇತ್ಥಂ ಯಃ ಪಠತೆ ನಿತ್ಯಂ ಋಣಮೋಚನಸಿದ್ಧಯೇ ಅನೃಣೋ ಜಾಯತೆ ಶೀಘ್ರಂ ಧನಂ ವಿಪುಲಮಾಪ್ನುಯಾತ್. ಸರ್ವಸಿದ್ಧಿಪ್ರದಂ ನೃಣಾಂ ಸರ್ವೈಶ್ವರ್ಯಪ್ರದಾಯಕಂ ತಸ್ಮಾತ್ ಸರ್ವಪ್ರಯತ್ನೇನ ಪಠೇತ್ ಸ್ತೋತ್ರಮಿದಂ ಸದಾ. ವಾಗೀಶಾಯಸ್ಯ ವದನೆ ಲಕ್ಷ್ಮೀರ್ಯಸ್ಯ ಚ ವಕ್ಷಸಿ ಯಸ್ಯಾಸ್ತೆ ಹೃದಯೇ ಸಂವಿತ್ತಂ ಶ್ರೀನೃಸಿಂಹಮಹಂ ಭಜೆ. ದೇವತಾಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಸಭಾಸ್ತಂಭಸಮುದ್ಭವಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಲಕ್ಷ್ಮ್ಯಾಲಿಂಗಿತವಾಮಾಂಕಂ ಭಕ್ತಾನಾಂ ವರದಾಯಕಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಆಂತ್ರಮಾಲಾಧರಂ ಶಂಖಚಕ್ರಾಬ್ಜಾಯುಧಧಾರಿಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸ್ಮರಣಾತ್ ಸರ್ವಪಾಪಘ್ನಂ ಕದ್ರೂಜವಿಷನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸಿಂಹನಾದೇನ ಮಹತಾ ದಿಗ್ವಿದ್ದಿಗ್ಭಯನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಪ್ರಹ್ಲಾದವರದಶ್ರೀಶಂ ದೈತ್ಯೇಶ್ವರವಿದಾರಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಕ್ರೂರಗ್ರಹೈः ಪೀಡಿತಾನಾಂ ಭಕ್ತಾನಾಮಭಯಪ್ರದಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. वेदवेदान्तयुग्देशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजाविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयुग्देशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजाविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयुग्देशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजाविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयुग्देशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। ದೇವತಾಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಸಭಾಸ್ತಂಭಸಮುದ್ಭವಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಲಕ್ಷ್ಮ್ಯಾಲಿಂಗಿತವಾಮಾಂಕಂ ಭಕ್ತಾನಾಂ ವರದಾಯಕಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಆಂತ್ರಮಾಲಾಧರಂ ಶಂಖಚಕ್ರಾಬ್ಜಾಯುಧಧಾರಿಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸ್ಮರಣಾತ್ ಸರ್ವಪಾಪಘ್ನಂ ತದ್ರೂಜವಿಷನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸಿಂಹನಾದೇನ ಮಹತಾ ದಿಗ್ವಿದ್ದಿಗ್ಭಯನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಪ್ರಹ್ಲಾದವರದಶ್ರೀಶಂ ದೈತ್ಯೇಶ್ವರವಿದಾರಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಕ್ರೂರಗ್ರಹೈಃ ಪೀಡಿತಾನಾಂ ಭಕ್ತಾನಾಮಭಯಪ್ರದಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ವೇದವೇದಾಂತಯುಗ್ಧೇಶಂ ಬ್ರಹ್ಮರುದ್ರಾದಿವಂದಿತಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಇತ್ತಂ ಯಃ ಪಠತೆ ನಿತ್ಯಂ ಋಣಮೋಚನಸಿದ್ಧಯೇ ಅನೃಣೋ ಜಾಯತೆ ಶೀಘ್ರಂ ಧನಂ ವಿಪುಲಮಾಪ್ನುಯಾತ್. ಸರ್ವಸಿದ್ಧಿಪ್ರದಂ ನೃಣಾಂ ಸರ್ವೈಶ್ವರ್ಯಪ್ರದಾಯಕಂ ತಸ್ಮಾತ್ ಸರ್ವಪ್ರಯತ್ನೇನ ಪಠೇತ್ ಸ್ತೋತ್ರಮಿದಂ ಸದಾ. ವಾಗೀಶಾಯಸ್ಯ ವದನೆ ಲಕ್ಷ್ಮೀರ್ಯಸ್ಯ ಚ ವಕ್ಷಸಿ ಯಸ್ಯಾಸ್ತೆ ಹೃದಯೇ ಸಂವಿತ್ತಂ ಶ್ರೀನೃಸಿಂಹಮಹಂ ಭಜೆ. ದೇವತಾಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಸಭಾಸ್ತಂಭಸಮುದ್ಭವಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಲಕ್ಷ್ಮ್ಯಾಲಿಂಗಿತವಾಮಾಂಕಂ ಭಕ್ತಾನಾಂ ವರದಾಯಕಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಆಂತ್ರಮಾಲಾಧರಂ ಶಂಖಚಕ್ರಾಬ್ಜಾಯುಧಧಾರಿಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸ್ಮರಣಾತ್ ಸರ್ವಪಾಪಘ್ನಂ ತದ್ರೂಜವಿಷನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸಿಂಹನಾದೇನ ಮಹತಾ ದಿಗ್ವಿದ್ದಿಗ್ಭಯನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಪ್ರಹ್ಲಾದವರದಶ್ರೀಶಂ ದೈತ್ಯೇಶ್ವರವಿದಾರಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಕ್ರೂರಗ್ರಹೈಃ ಪೀಡಿತಾನಾಂ ಭಕ್ತಾನಾಮಭಯಪ್ರದಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ವೇದವೇದಾಂತಯುಗ್ಧೇಶಂ ಬ್ರಹ್ಮರುದ್ರಾದಿವಂದಿತಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಇತ್ತಂ ಯಃ ಪಠತೆ ನಿತ್ಯಂ ಋಣಮೋಚನಸಿದ್ಧಯೇ ಅನೃಣೋ ಜಾಯತೆ ಶೀಘ್ರಂ ಧನಂ ವಿಪುಲಮಾಪ್ನುಯಾತ್. ಸರ್ವಸಿದ್ಧಿಪ್ರದಂ ನೃಣಾಂ ಸರ್ವೈಶ್ವರ್ಯಪ್ರದಾಯಕಂ ತಸ್ಮಾತ್ ಸರ್ವಪ್ರಯತ್ನೇನ ಪಠೇತ್ ಸ್ತೋತ್ರಮಿದಂ ಸದಾ. ವಾಗೀಶಾಯಸ್ಯ ವದನೆ ಲಕ್ಷ್ಮೀರ್ಯಸ್ಯ ಚ ವಕ್ಷಸಿ ಯಸ್ಯಾಸ್ತೆ ಹೃದಯೇ ಸಂವಿತ್ತಂ ಶ್ರೀನೃಸಿಂಹಮಹಂ ಭಜೆ. ದೇವತಾಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಸಭಾಸ್ತಂಭಸಮುದ್ಭವಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಲಕ್ಷ್ಮ್ಯಾಲಿಂಗಿತವಾಮಾಂಕಂ ಭಕ್ತಾನಾಂ ವರದಾಯಕಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಆಂತ್ರಮಾಲಾಧರಂ ಶಂಖಚಕ್ರಾಬ್ಜಾಯುಧಧಾರಿಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸ್ಮರಣಾತ್ ಸರ್ವಪಾಪಘ್ನಂ ತದ್ರೂಜವಿಷನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸಿಂಹನಾದೇನ ಮಹತಾ ದಿಗ್ವಿದ್ದಿಗ್ಭಯನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಪ್ರಹ್ಲಾದವರದಶ್ರೀಶಂ ದೈತ್ಯೇಶ್ವರವಿದಾರಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಕ್ರೂರಗ್ರಹೈಃ ಪೀಡಿತಾನಾಂ ಭಕ್ತಾನಾಮಭಯಪ್ರದಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ವೇದವೇದಾಂತಯುಗ್ಧೇಶಂ ಬ್ರಹ್ಮರುದ್ರಾದಿವಂದಿತಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಇತ್ತಂ ಯಃ ಪಠತೆ ನಿತ್ಯಂ ಋಣಮೋಚನಸಿದ್ಧಯೇ ಅನೃಣೋ ಜಾಯತೆ ಶೀಘ್ರಂ ಧನಂ ವಿಪುಲಮಾಪ್ನುಯಾತ್. ಸರ್ವಸಿದ್ಧಿಪ್ರದಂ ನೃಣಾಂ ಸರ್ವೈಶ್ವರ್ಯಪ್ರದಾಯಕಂ ತಸ್ಮಾತ್ ಸರ್ವಪ್ರಯತ್ನೇನ ಪಠೇತ್ ಸ್ತೋತ್ರಮಿದಂ ಸದಾ. ವಾಗೀಶಾಯಸ್ಯ ವದನೆ ಲಕ್ಷ್ಮೀರ್ಯಸ್ಯ ಚ ವಕ್ಷಸಿ ಯಸ್ಯಾಸ್ತೆ ಹೃದಯೇ ಸಂವಿತ್ತಂ ಶ್ರೀನೃಸಿಂಹಮಹಂ ಭಜೆ. ದೇವತಾಕಾರ್ಯಸಿದ್ಧ್ಯರ್ಥಂ ಸಭಾಸ್ತಂಭಸಮುದ್ಭವಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಲಕ್ಷ್ಮ್ಯಾಲಿಂಗಿತವಾಮಾಂಕಂ ಭಕ್ತಾನಾಂ ವರದಾಯಕಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಆಂತ್ರಮಾಲಾಧರಂ ಶಂಖಚಕ್ರಾಬ್ಜಾಯುಧಧಾರಿಣಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸ್ಮರಣಾತ್ ಸರ್ವಪಾಪಘ್ನಂ ತದ್ರೂಜವಿಷನಾಶನಂ ಶ್ರೀನೃಸಿಂಹಂ ಮಹಾವೀರಂ ನಮಾಮಿ ಋಣಮುಕ್ತಯೇ. ಸಿಂಹನಾದೇನ ಮಹತಾ ದಿಗ್ವಿದ್ದಿಗ್ಭಯನಾಶನಂ. श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं तद्रूजाविशनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विद्दिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं तद्रूजाविशनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विद्दिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं तद्रूजाविशनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विद्दिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये। अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयुग्धेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयुग्धेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयुग्धेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। वागीशा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं श्रीनृसिंहमहं भजे। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजाविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विद्दिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा।